नमो भजं वै श्रवणाय कुर्महे वै श्रवणाय महाराजाय नमः महाराजमाधिपत्यमयं समन्तपर्यायी तस्यात् समुद्रपर्यन्ताय एकराळिते अवीक्षतस्य कामप्रेर्विश्वे देवाः सभासरयिते तस्मै ब्रह्म च ब्रह्मा च ज्योतिर्दिं प्रजां वदो बाहुभ्यां गमति सम्पतत्रयर्द्यावा भूमे जनयं देव एकाः तन्नो दन्ते प्रचोदयात् मन्त्रपुष्पाञ्जलिं समर्पयामि अनितानि विनश्यन्ते प्रदक्षिण पदे पदे दक्षिणान् समर्पयामि सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः नमस्कारान् समर्पयामि यस्य स्मृत्या योनौ सम्पूर्णता याति सद्यो वन्दे तमच्युतान् सद्यो वन्दे तमच्युतान् यत्कृता पूजनेन Oh